पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। इदानीं अहं किञ्चित् पूर्वभूमिकां वदामि। तदनन्तरं वयम् अग्रे अस्माकं कथायाः अग्रे वयं गच्छामः। तत्र वयं जानीमः पिङ्गळको नाम सिंहः। पिङ्गळको नाम सिंहस्य सञ्जीवको नाम वृषभः। तेन सह मैत्री जाता। तेन कारणेन पिङ्गळकः पूर्ण वननियमान् त्यक्त्वा ग्रामनियमान् स्वीकृतवान्। तेन किं भवति, सः अन्यजन्तूनां हननादिकं त्यक्तवान्। तेन सह ये अन्यप्राणिनः सन्ति मांसाहारिणः, तेषां बहु कष्टम् अभवत्। राजा स्वयं तत्र तस्य भुक् तेन सह मैत्री कृता, तर्हि कष्टम् अभवत्। एतस्मिन् अन्तराळे कर्णकदमनकौ इति तौ वस्तुतः राजभवने पूर्वम् आस्तां, तदनन्तरं निष्कासितौ, तदनन्तरं पुनः केनचित् प्रकारेण पुनरागतौ। परन्तु सञ्जीवकपिङ्गळकयोः मैत्री निर्माणे दमनकस्य महत्त्वपूर्णं योगदानम् आसीत्। सः एव एतत् सर्वं कारितवान्। दमनको नाम शृगालकः, करटकः दमनकः इति तौ। तर्हि इदानीं तौ द्वौ दुःखितौ। वस्तुतः इदानीं राजभवने तयोः स्थानमेव नास्ति इति जातं। किमर्थं? पिङ्गळकसञ्जीवकयोः मैत्री तावती वर्धिता। तर्हि इदानीं तौ द्वौ मिलित्वा चिन्तयतः कथम् एतयोः मैत्र्याः विश्लेषणं कुर्मः इति। तर्हि तदाधारेण इतः पूर्वतनम् एकां कथां दमनकः उक्तवान्। तां कथां कथं स्वयं कृत अपराधेन कथं भवति इति वयम् आषाढभूतिकथां दृष्टवन्तः। इदानीं तदापि करटकः इति दमनकस्य मित्रं, तस्य संशयः न निवारितः भवति। एवं तयोः मैत्री विश्लेषणं वयं कर्तुं शक्नुमः वा इति तस्य संशयः। तर्हि दमनकः तम् इतोपि विश्वासयितुं तस्य प्रयत्नः। सः वदति तत्र, सुप्रयुक्तस्य दम्भस्य ब्रह्माप्यन्तं न गच्छति, कौलिको विष्णुरूपेण राजकन्यां निषेवते इति सा कथा वस्तुतः गतसप्ताहे अस्माभिः आरब्धा। एवमस्ति, यदि किमपि कार्यं तत्र कथमस्ति, मायाप्रयोगः अपि यदि सम्यक् कृतः भवति चेत् ब्रह्मापि तस्य अन्तं ज्ञातुं न शक्नोति इति। अर्थात् सः दमनकं करटकं कन्विन्स् कर्तुं विश्वासयितुं प्रयत्नः निश्चयेन एतत् सर्वं साध्यमस्ति। अर्थात् पिङ्गळकसञ्जीवयोगयोः मध्ये या मैत्री अस्ति, तां मैत्रीं विश्लेषयितुं शक्यते एव, तत्र संशयः नास्ति। मायाप्रयोगेण सर्वं वशं भवति यदि सम्यक् प्रयुज्यते चेत् इति। तदर्थम् एका कथा आरब्धा। तत्र एवमस्ति, किं कथायाः नाम मिथ्या विष्णुकौलिककथा इति। तत्र तस्य आरम्भः कृतः मया ह्यः गतसप्ताहे। मिथ्या विष्णुकौलिककथा इति केवलं पुनरेकवारं यथा वयं पुनरेकवारं दृष्ट्वा किञ्चित् दृष्ट्वा वयम् अग्रे गच्छामः। तत्र एवमस्ति, कस्मिंश्चित् नगरे कश्चन कौलिकः रथकारो मित्रे प्रतिवसतः स्म। कौलिकः इत्युक्ते तन्तुवायः।
कश्चन तन्तुवायः अनन्तरं कश्चन एकः रथकारः। एतयोः द्वयोः मध्ये महती मैत्री आसीत्। तत्र च तौ बाल्यात् प्रभृति सहचारिणौ परस्परम् अतीव स्नेहपरौ सदा एकस्थानविहारिणौ कालं नयतः। स्पष्टं, तत्र तौ बाल्यात् प्रभृति बाल्यकालतः आरभ्य सहचारिणौ एतौ द्वौ कौलिकः रथकारः च एतयोः द्वयोः सहचारित्वम् आर्थितः अस्ति। परस्परम् अतीव स्नेहपरौ तयोः द्वयोः अत्यन्तं स्नेहः अपि अस्ति परस्परं। सदा एकस्थानविहारिणौ सर्वदा एकस्मिन्नेव स्थाने, यत्र रथकारः गच्छति तत्र कौलिकः भवति, यत्र कौलिकः भवति तत्र रथकारः भवति इति सदा एकस्थानविहारिणौ कालं नयतः इति अस्ति। तर्हि अथ कदाचित् तत्र अधिष्ठाने कस्मिंश्चित् देवायतने यात्रामहोत्सवः संवृत्तः। तत्र किं जातं, तत्र कस्मिंश्चित् मन्दिरे यदा यात्रामहोत्सवः आरब्धः, तत्र यथेष्टं जनाः आगताः। तत्र च नटनर्तकाः, चारणसङ्कुलाः, नानादेशागतजनावृते तौ सहचरौ भ्रमन्तौ। यदा एवं तत्र भ्रमन्तौ स्तः, तत्र एतस्मिन् प्रदेशे तत्र नटाः आगताः, नर्तकाः आगताः, गायकाः, चारणसङ्कुले नानादेशादागतजनावृते इति भिन्नभिन्नदेशेभ्यः जनाः आगताः। तत्र जनावृते प्रदेशे तौ सहचरौ भ्रमन्तौ इति शत्रुप्रत्ययः। तत्र भ्रमणं कुर्वन्तौ काञ्चित् राजकन्यां करेणुकारूढां सर्वलक्षणसनाथां कञ्चुकी वर्षधर परिवारितां देवतादर्शनार्थं समायातां दृष्टवन्तौ। एतौ द्वौ तत्र काचित् राजकन्यां दृष्टवन्तौ। सा कीदृशी आसीत्? करेणुकारूढा आसीत्। तस्याः हस्ते काचित् करेणुकारूढा आसीत्। करेणुका नाम हस्तिनी तस्याः उपरि उपविष्टा आसीत्। करेणुकः इति हस्ति, करेणुका इति हस्तिनी। सामान्यतः बालगजस्य करेणुकः इत्युच्यते। यदा करेणुका इति गजनी अथवा गजा, तत्र करेणुका इति उच्यते, गजी इति वदति तत्र। तर्हि सा तत्र आगता। पुनः तया सह सर्वलक्षणसनाथा आसीत्। तत्र सर्वलक्षणसम्पन्ना आसीत्। सा सर्वलक्षणसम्पन्ना आसीत्, सर्वलक्षणयुक्ता आसीत्। तर्हि तादृशी सा तत्र आगता। अनन्तरं तया सह कञ्चुकी वर्षधर परिवारिता। कञ्चुकी इति अन्तःपुररक्षकः। कञ्चुकी इति अन्तःपुररक्षकः भवति। अनन्तरं वर्षवरः इति ते अन्तःपुरसेवकाः भवन्ति, सामान्यतः नपुंसकाः भवन्ति। तत्र तादृशाः वर्षधरः इति उच्यते। अन्तःपुरसेवकः नपुंसकादयः देवतादर्शनार्थं समायातां दृष्टवन्तौ। तां दृष्ट्वा अथ असौ कौलिकः तां दृष्ट्वा तत्र किं जातमिति विशार्दितः इव दुष्टग्रहगृहीतः इव कामशरैः हन्यमानः सहसा भूतले निपपात। तस्य किं जातं? राजकन्यां दृष्ट्वा एष कौलिकः मूर्खः, तस्याः उपरि मोहः उत्पन्नः। किं जातम् इति पश्यतु। तस्य विशार्दितः इव, अर्थात् विशार्दितः इव इत्युक्ते एवं काममोहेन विषपीडितः इव अथवा दुष्टग्रहगृहीत इव, केनापि दुष्टग्रहेण गृहीतः इव कामशरैः हन्यमानः, कामपीडितः भूत्वा सहसा भूतले निपपात। सः तत्र पतितवान्। कुत्र? भूतले एव तं दृष्ट्वा। अथ तम् एवं किमस्ति? अथ तं तदवस्थम् अवलोक्य किं जातम् इत्युक्ते रथकारः तद्दुःखदुःखितः आप्तपुरुषैः तं
समुक्षिप्य स्वगृहम् आनाययत् इति अस्ति। अर्थात् इदानीम् एतस्य अवस्थां दृष्ट्वा एषः अत्यन्तं दुःखितः जातः। अत्यन्तं दुःखितः भूत्वा सः केनापि कथञ्चित् ततः तम् उत्थापितवान्। किं कृतवान्? रथकारः तद्दुःखदुःखितः, तद् रथकारस्य दुःखं कौलिकस्य दुःखं दृष्ट्वा, तस्य दुःखं दृष्ट्वा दुःखितः जातः कौलिकः। तर्हि तद्दुःखदुःखितः इति, तद्दुःखदुःखितः आप्तपुरुषैः तत्र केचन आप्तजनाः आसन्, तान् सर्वं स्वीकृत्य आप्तजनानां सहायेन किं कृतवान्? सः तम् उत्थाप्य किं कृतवान्? समुक्षिप्य इत्युक्ते ततः उत्थाप्य किं कृतवान्? स्वगृहम् आनाययत्, स्वस्य गृहम् आनीतवान्। सः कस्य? रथकारस्य गृहम् आनीतवान्। तत्र च विविधैः शीतोपचारैः चिकित्सकोपदिष्टैः मन्त्रवादिभिः उपचर्यमाणः चिरात् कथञ्चित् सचेतनः बभूव। कष्टं पश्यतु तस्य। सः किं कृतवान्? एषः बहु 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 अत्यन्तं मोहवशात् पीडितः आसीत्। मोहवशात् पीडितः आसीत् इति कृत्वा सः पूर्वमेव वयं दृष्टवन्तः। सः कीदृशः अभवत्? मोहालस्यम् अभवत्, तस्य मोहालस्यम् अभवत्। तर्हि एषः किं कृतवान्? तत्र च विविधैः शीतोपचारैः भिन्नभिन्नप्रकारस्य शीतोपचारान् कृतवान्। तस्य कथञ्चित् जलस्थापनं मुखे, यदा वयं जानीमः न, तस्य यदा कोऽपि बोधरहितः भवति तस्य उपरि जलं स्थापयति। एवं शीतोपचारैः चिकित्सकोपदिष्टैः, अनन्तरं केचन यदा चिकित्सकोपदिष्टैः शीतोपचारैः इति, वैद्यैः निर्दिष्टैः शीतोपचारैः मन्त्रवादिभिः उपचर्यमाणः। अनन्तरं केचन मन्त्रवादिनः तत्र आगताः, तैः यत्किमपि उपचारमुक्तं तदपि कृतं। मन्त्रवादिभिः उपचर्यमाणः चिरात् कथञ्चित् सचेतनः बभूव। बहु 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 कष्टमभवत्। महता कष्टेन इदानीं कथञ्चित् तस्य चेतना प्राप्ता। तस्य इदानीं सः सचेतनः जातः, इत्युक्ते तस्य बोधः आगतः। यदा बोधरहितः आसीत्, इदानीं किञ्चित् बोधः आगतः। अचेतनः आसीत्, इदानीं सचेतनः बभूव। ततः रथकारेण पृष्टः। इदानीं रथकारः तं पृष्टवान्। रथकारः पृष्टवान्, अरे तत्र तस्य भवतः किं जातम् इदानीम् इति रथकारः तत्र पृष्टवान्। तत्र पश्यतु द्वयोः सम्भाषणं। भो मित्र किमेवं त्वम् अकस्मात् विचेतनः सञ्जातः? अरे भवान् विचेतनः किमर्थं सञ्जातः? भवतः चेतना किमर्थं नष्टा? किं जातं तत्र इति तत् कथ्यताम् आत्मस्वरूपम्। अर्थात् तत्र कीदृशी स्थितिः भवते जाता, भवान् कृपया मां बोधयतु, मां वदतु इति रथकारः कमुक्तवान्? कौलिकम् उक्तवान्। सः आह, कः? कौलिकः। कौलिकः वदति, वयस्य यद्येवं तत् शृणु मे रहस्यं, येन सर्वाम् आत्मवेदनां ते वदामि। यदि त्वां मां सुहृदं मन्यसे, ततः काष्ठप्रदानेन प्रसादः क्रियताम्। क्षम्यतां यद्वा किञ्चित् प्रणयादिरेगात् अयुक्तं तव मया अनुष्ठितम् इति तयोः मध्ये यदा तत्र संवादः। सः कौलिकः वदति, किं वदति? किं रथकारेण पृष्टः, एवं मित्र किं जातं? सः आह, कः? एषः कौलिकः वदति, मित्र तर्हि तत् शृणु मे रहस्यम्। इदानीं मम रहस्यं भवान् शृणोतु। अनन्तरं येन सर्वम् आत्मवेदनां ते वदामि। मम सर्वां वेदनां, मम सर्वं दुःखम् अहम् इदानीं भवतः पुरतः निवेदयामि, ते वदामि, भवन्तं सूचयामि।
यदि त्वं मां सुहृदं मन्यसे, यदि त्वं मां सुहृदं मन्यसे, यदि भवान् मां मित्रमिति चिन्तयति अथवा मित्रमिति अङ्गीकरोति, किं करणीयं भवता? ततः काष्ठप्रदानेन, ततः काष्ठप्रदानेन अनुग्रहं करोतु। काष्ठप्रदानेन प्रसादः क्रियताम् इत्युक्ते तत् किञ्चित् भिन्नार्थे अस्ति। काष्ठप्रदानं करोतु इत्युक्ते किञ्चित् काष्ठमानीय तस्मै ददातु इत्यर्थः नास्ति। काष्ठप्रदानं नाम मम शरीरस्य दाहकर्म करोतु इति आशयः। काष्ठप्रदानेन इत्युक्ते तस्य आशयः नाम किमस्ति? भवान् मम शरीरस्य अग्निस्पर्शं कारयतु, अर्थात् माम् इदानीं शीघ्रातिशीघ्रं मां भस्मीकरोतु इति। तदेव तस्य आशयः। ततः काष्ठप्रदानेन प्रसादः क्रियताम्। क्षम्यतां यद्वा किञ्चित् प्रणयातिरेकात् अयुक्तं तव मया अनुष्ठितम्। अतिस्नेहात् मया भवतः विषये किं यदि अनुचितं किमपि मया उक्तं तत्सर्वं कृपया भवान् क्षमां करोतु। एतावत्पर्यन्तम् आवयोः मैत्री आसीत्। तस्मिन् कालखण्डे मम पक्षतः भवते किञ्चित् किमपि अनिष्टकरं किमपि जातं तर्हि कृपया भवान् मम उपरि क्षमां करोतु इति एषः वदति। तदेव क्षम्यतां यद्वा किञ्चित् प्रणयातिरेकात्, अस्माकम् आवयोः मध्ये महती मैत्री आसीत्। तद् मैत्री अतिरेकेण, मैत्री कारणेन यदि अयुक्तं तव मया अनुष्ठितं चेत् कृपया क्षम्यताम्। एषः इदानीं कौलिकः इहलोकवासं त्यक्तुम् इच्छति, अर्थात् तादृशमोहितः जातः सः। इदानीम् अग्रे पश्यामः। सः वदति सोऽपि इत्युक्ते कः? एषः रथकारः। सोऽपि तदाकर्ण्य बाष्पपिहितनयनः सगद्गतम् उवाच। एषः रथकारः अपि मित्रस्य दुःखं दृष्ट्वा अत्यन्तं दुःखितः जातः। तस्य नेत्राभ्याम् अश्रूणि निर्गतानि। सः तदाकर्ण्य तश्रुत्वा बाष्पपिहितनयनः, बाष्पाभ्यां पिहितनयनः जातः। तस्य दृष्टिरेव तत्र अपवारिता अभवत् अश्रुभिः। सः सगद्गतम् उवाच। सगद्गतं सः उक्तवान्, किं वयस्य यत्किञ्चित् दुःखकारणं तद्वद। अरे भवते यत्किमपि दुःखमस्ति तत् कृपया मां बोधय, कृपया मां वदतु। अहं येन प्रतीकारः क्रियते यदि शक्यते कर्तुं, यदि अहं किमपि कर्तुं शक्नोमि तर्हि निश्चयेन अहं तस्य परिहारमपि करिष्यामि। तस्मात् भवान् भवतः यत्किञ्चित् दुःखकारणम् अस्ति तत् कृपया मां बोधय इति। येन प्रतीकारः क्रियते यदि शक्यते कर्तुम्, अर्थात् यदि कर्तुम् अहं शक्नोमि, यदि तादृशम् अस्ति किमपि परिहारं कर्तुं शक्नोमि, प्रतीकारं कर्तुं शक्नोमि, तर्हि अहं निश्चयेन अहं करिष्यामि इति सः वदति। तर्हि सः अनन्तरं तदुक्त्वा एवं वदति, उक्तं च किम् उक्तम् अस्ति? औषधानां सुमन्त्राणां बुद्धेश्चैव महात्मनाम् असाध्यं नास्ति लोकेऽत्र यद्ब्रह्माण्डस्य मध्यकम् इति एकं सुभाषितं वदति। किं वदति? औषधानां सुमन्त्राणां बुद्धेश्चैव महात्मनाम् इति। अरे एवं तथा लोके एवं नास्ति। अस्मिन् जगति औषधानाम् इत्युक्ते रसायनादिभिः दिव्यौषधैः, सुमन्त्राणाम् अर्थात् उत्तम मन्त्रतन्त्रादिभिः, महात्मनां बुद्धेः चैव, महात्मनाम् अर्थात् महात्मनां बुद्धेश्चैव, यदा ये तपस्विनः जनाः भवन्ति तेभ्यः बुद्ध्या च असाध्यं लोके नास्ति, अर्थात् असाध्यं तादृशं किमपि लोके साधयितुम् अशक्यं किमपि नास्ति। लोके साधयितुम् अशक्यं किमपि लोके तादृशं नास्ति। यद्ब्रह्माण्डस्य मध्यकम् इति उक्तं। तर्हि अत्र एतस्मिन् जगति, एतस्मिन् ब्रह्माण्डस्य मध्ये तत्र किमस्ति? एतद् एकं तु उत्तम औषधेन, अन्यथा उत्तम मन्त्रतन्त्रैः, अन्यथा महात्मनां बुद्ध्या
असाध्यं यत्किमपि अस्य ब्रह्माण्डस्य मध्ये किमपि तादृशम् असाध्यं किमपि नास्ति। तदेषां चतुर्णां यदि साध्यं तत्र यत् पूर्वोक्त एतैः यत् साध्यमस्ति तर्हि रसायनादिभिः दिव्यौषधैः मन्त्रतन्त्रादिभिः अथवा तत्र तपस्विभिः महात्मनाम् इति उक्तं तत्र अथवा बुद्ध्या च यत्किमपि तत्र भिन्नं भिन्नमस्ति। क्षम्यतां भवन्तः म्यूट् कुर्वन्तु कृपया। असाध्यं नास्ति लोकेऽत्र यद्ब्रह्माण्डस्य मध्यकम् इति अस्ति। तर्हि तदेषां चतुर्णां यदि साध्यं भविष्यति तदाह साधयिष्यामि। अर्थात् अहम् एतैः चतुर्भिः यदि साध्यं तर्हि अहं भवतः प्रतीकारं करिष्यामि। तस्मात् भवान् कृपया मां बोधय इति सः वदति। एतत् श्रुत्वा सः किं वदति इत्युक्ते सः वदति कौलिकः आह। कौलिकः किं वदति? वयस्य एतेषाम् अन्येषाम् अपि सहस्राणाम् उपायानाम् असाध्यं तन्मे दुःखम्। एषः इदानीं वदति, सः निश्चितवान् पूर्वमेव। कौलिकः वदति, हे वयस्य, हे मित्र, एतेषाम् अन्येषामपि, अर्थात् इदानीं भवान् यदुक्तवान् एतैः चतुर्भिः उपायैः त्यजतु भवान्, अन्यैः सहस्रैः उपायैः अपि, तदेव एतेषाम् अन्येषामपि सहस्राणाम्, एतानि इदानीं भवान् चत्वारि उक्तवान्, परन्तु इतोपि अन्येषामपि सहस्राणाम् उपायानाम् असाध्यं तन्मे दुःखम्। अर्थात् मम दुःखस्य परिहारः तु न भवति, तादृशं दुःखमस्ति मम, ततोपि किमपि न भवति, तन्मे दुःखम्। तस्मात् मम मरणे मा कालक्षेपं कुरु। तस्मात् मम शीघ्रातिशीघ्रं मम मरणं भवतु, मम मरणे कालक्षेपः मास्तु, शीघ्रातिशीघ्रं भवतु इति अत्यन्तं निराशया अत्यन्तं दुःखेन कौलिकः रथकारं प्रति एवं वदति, मरणनिश्चयं कृतवान्। रथकारः आह। रथकारः वदति, भो मित्र, यद्यप्यसाध्यं तथापि निवेदय। अस्तु, एतद् असाध्यमस्ति, अहमपि अङ्गीकृतवान्, तथापि भवान् मां वदतु, भवतः दुःखं किमस्ति इति वदतु। भवान् यदि किमपि न भवति इति अहम् अङ्गीकरोमि, तथापि वदतु। भो मित्र, यद्यप्यसाध्यं तथापि निवेदय, येन अहमपि तदसाध्यं मत्वा त्वया सह वह्नौ प्रविशामि, न क्षणमपि त्वद्वियोगं सहिष्ये, एष मे निश्चयः इति। अरे, रथकारः अपि इदानीम् अत्यन्तम् एकं महत्त्वपूर्णं निर्णयं कृतवान्। सोऽपि वदति किं, यदि असाध्यमस्ति चेदपि वदतु, येन अहमपि तद् असाध्यं मत्वा त्वया सह वह्नौ प्रविशामि, अहमपि भवता सह मरणं करिष्यामि, न क्षणमपि त्वद्वियोगं सहिष्ये, न क्षणमपि, अर्थात् ईषत् कालपर्यन्तमपि भवतः वियोगम् अहं सोढुं न शक्नोमि, एष मे निश्चयः, एष मम निश्चयः इति रथकारस्य स्नेहातिरेकः तत्र। अर्थात् एतयोः मैत्री तादृशी। सः वदति, भवान् यदि मरणं स्वीकरोति अहमपि तदेव करिष्यामि, अहमपि भवता सह वह्नौ प्रविशामि इति उक्तवान्। कौलिकः आह। एतत् श्रुत्वा सः वदति, किं वदति? तत्र वयस्य, इदानीं सः तस्य दुःखं निवेदयति। वयस्य या असौ राजकन्या करेणुकारूढा तत्र उत्सवे दृष्टा, तस्याः दर्शनानन्तरं मकरध्वजेन मम इयम् अवस्था विहिता। इदानीं सत्य दुःखकारणं निवेदयति। अरे, वयम् उत्सवार्थं गतवन्तः, तत्र एका राजकन्या दृष्टा, कुत्र? करेणुकारूढा, सा हस्तिनी तस्याः उपरि आरूढा आसीत्, तत्र उत्सवे दृष्टा। तस्याः दर्शनानन्तरं, तस्याः राजकन्यायाः दर्शनानन्तरं मकरध्वजेन, कामदेवेन मम कामपीडया
मम इयम् अवस्था विहिता, मम एतादृशी अवस्था सञ्जाता, तत्र शक्नोमि तद्वेदना, तन्न शक्नोमि तद्वेदनां सोढुम्। इदानीं तां वेदनां सोढुम् अहं न शक्नोमि, अहं तन्न शक्नोमि तद्वेदनां सोढुम्। तस्याः उपरि मम अनुरागः जातः। तथा च उक्तम्। तत्र एवमस्ति, तत्र इतोपि एकं सः अपि अत्र एकैकपात्राणि स्व अनुकूलान् श्लोकान् वदति, स्वस्व अनुकूलान् श्लोकान् सर्वे पात्राणि तत्र सर्वे वदन्ति। अत्र एषः वदति, मत्तेभ कुम्भ परिणाहिनि कुङ्कुमार्द्रे तस्या पयोधरयुगे रथखेत खिन्नः वक्षो निधाय भुज पंजर मध्यवर्ती स्वप्स्ये कदा क्षणमवाप्य तदीय संगम इति वदति सः। सः वदति तत्र किमस्ति, तस्याः राजकुमार्याः संगम प्राप्य तया सह संगम कृत्वा तत्र कामकेळि परिश्रान्तः भूत्वा तस्याः वक्षसि शिरः स्थापयित्वा एवं तत्र क्षणकालं यावद् वा कदा अहं शयनं करिष्यामि इति तस्य मोहः। तया सह संगे, तया सह तत्र तया सह जीवने तस्याः वक्षसि शिरः स्थापयित्वा निद्रायां तस्य एवं महान् मोहः इति सः तत् कदा अहं तादृशं शयनं करिष्यामि इति सः तत्र तस्य वेदनां मित्रं प्रति प्रतिपादयति। तथा च इत्युक्त्वा अग्रिमश्लोकः अपि अस्ति, केषाञ्चन श्लोकानाम् अहं स्किप् करोमि, समानः आशयः इति कृत्वा तत्र अग्रे गच्छामः। रथकारः अपि एवं सकामं तद्वचनम् आकर्ण्य सस्मितम् इदमाह। अरे एतत् श्रुतवान् कः? रथकारः। रथकारस्य इदानीम् आनन्दः जातः। सः वदति, रथकारः अपि एवं सकामं तद्वचनम् आकर्ण्य, अरे अत्यन्त कामपीडया एतस्य वचनं श्रुत्वा सस्मितम् इदमाह। किञ्चित् हसित्वा विहस्य सः एवम् उक्तवान्, वयस्य यद्येवं तर्हि दिष्ट्या सिद्धं न प्रयोजनं, तदद्यैव तया सह समागमः क्रियताम्। अरे एतद् वा कार्यम्, एतद् अत्यन्तं लघु कार्यम्, एतद् भवान् कार्यम् अभवत् इत्येव चिन्तयतु। दिष्ट्या तत्र वदति सः, दिष्ट्या किं वदति, वयस्य दिष्ट्या सिद्धं न प्रयोजनं। सः वदति अद्यैव, सः वदति इदानीम् अद्यैव भवतः कार्यम् अभवत् दिष्ट्या, अर्थात् दैवेन भवतः कार्यम् अद्यैव तद्भवति, सिद्धं न प्रयोजनं भवतः, अद्यैव तया सह समागमः क्रियताम्, अद्यैव भवान् तया सह समागमं कर्तुं शक्नोति, भवतः कार्यं तु सिद्धमेव अस्ति, इदानीं भवता चिन्ता एव न करणीया इति सः वदति। तर्हि कथं करोति इति पश्यामः। एतत्तु सः अत्यन्त सरलतया वदति, कया सह समागमः? राजकन्यया सह। वदति रथकारः, कं प्रति वदति? तन्तुवायं प्रति। पश्यतु इदानीम् अग्रे कथा कथं गच्छति इति। सः वदति, कौलिकः, कौलिकस्य एतत् श्रुत्वा कौलिकः तन्तुवायस्य बहु हासः जातः। सः वदति, वयस्य यत्र कन्या अन्तःपुरे वायुं मुक्त्वा न अन्यस्य प्रवेशः अस्ति। अरे तत्र वायुं विहाय अन्यस्य कस्यापि प्रवेशः नास्ति तस्याः अन्तःपुरे। तादृश टाइट सेक्युरिटी अस्ति तत्र। तत्रत्य विषये भवान् वदति, यत्र कन्या अन्तःपुरे वायुं मुक्त्वा न अन्यस्य प्रवेशः अस्ति, तत्र रक्षापुरुषाधिष्ठिते कथं मम तया सह समागमः? तत्र यथेष्टं रक्षापुरुषाः भवन्ति, रक्षापुरुषाः तत्र यथेष्टं भवन्ति, तत्र कथं मम तया सह समागमः भवति? तत् किं माम् असत्यवचनेन विडम्बयसि भवान्? माम् असत्यवचनेन विडम्बयसि? विडम्बयसि इति प्रयोगः अस्ति। विडम्बयसि इति तत्र उपहासं करोति इत्यर्थः। विडम्बः नाम उपहासः। यदि कोऽपि मां विडम्बयसि भवान्, उपहासं करोति वा इति पृच्छति। रथकारः आह, मित्र पश्य मे बुद्धिबलम्। इदानीं वदति, मम बुद्धिबलं भवान् पश्यतु। एवम् अभिधाय तत्क्षणं कथाः सन्ति, कथासु भवान्तः कथारूपेण एतत् सर्वं द्रष्टव्यं, तत्र तत्त्वानि स्वीकरणीयानि। एवम् अभिधाय तत्क्षणात् कीलकसञ्चारिणं
वैनतेयं बाहुयुगलं वरुणवृक्षदारुणा शङ्खचक्रगदा पद्मान्वितं स किरीटकौस्तुभम् अघटयत्। सः किं कृतवान्? सः रथकारः। सः किं कृतवान्? कीलकसञ्चारिणम् इति उक्तं तत्र। कीलकसञ्चारिणम् इति कीलकस्य, यदा वयं जानीमः न, पाञ्चालिकाः भवन्ति, तत्र यदा चावि की ददाति, कुञ्चिकां ददाति, तद् नृत्यं करोति, तद् गायति इत्यादिकम् एक्शन्स् करोति इति कुञ्चिका कीलक इति उपयुज्य तथा चलन एक गरुडस्य निर्माणं कृतवान्। सः किं कृतवान्? तत्क्षणात् कीलकसञ्चारिणम्, अतः चावि दत्त्वा यदा सञ्चरति तादृश एक कीलकसञ्चारिणं वैनतेयं गरुडस्य निर्माणं कृतवान्। अनन्तरं कृत्रिमबाहुयुगलं निर्मितवान्, अर्थात् बाहुयुगलं हस्तद्वयं निर्मितवान्। पुनः वरुणवृक्षदारुणा, वरुणवृक्षस्य काष्ठेन सः किं कृतवान्? पुनः वरुणवृक्षस्य काष्ठेन घण्टेन शङ्खं चक्रं गदा पद्मम् इत्यादिकं निर्मितवान्। अनन्तरम् एक किरीटं निर्मितवान्। अनन्तरं कौस्तुभमणिरपि घटितवान्। एतत् सर्वं सः रथकारः निर्मितवान्। एतत् सर्वं विष्णोः आभूषणानि। गरुडस्य निर्माणम् अभवत्, एक्स्ट्रा बाहुद्वयं निर्मितवान् सः। पुनः किं किं शङ्ख चक्र गदा पद्मान्वितं सकिरीटं कौस्तुभम् अघटयत्। तत्सर्वं सः किं कृतवान्? ततः तस्मिन् कौलिके समारोप्य विष्णुचिह्नितं कृत्वा कीलकसञ्चरण विज्ञानं च दर्शयित्वा प्रोवाच। इदानीं किं कृतवान्? बाहुयुगलं फिट्टिङ्ग् कृतं, तदनन्तरं पुनः किं किम् अभवत्? तद् विष्णुचिह्नितं सर्वं कृत्वा इदानीं कौलिकः विष्णुरूपः जातः। अर्थात् एक्स्ट्रा फिट्टिङ्ग् हस्तद्वयम् आगतं, किरीट कुण्डल इत्यादि सर्वम् आगतं, कौस्तुभ आगतं, शङ्ख चक्र गदा पद्मम् आगतम्। इदानीं पूर्णरूपेण विष्णुचिह्नितं कृत्वा कीलकसञ्चार, कथं तद् कीलकम् उपयुज्य गरुडस्य सञ्चालनं करणीयम् इति तदपि शिक्षितवान्। कीलकसञ्चरणविज्ञानं च दर्शयित्वा प्रोवाच, उक्तवान्। किम् उक्तवान्? वयस्य अनेन विष्णुरूपेण गत्वा कन्यान्तःपुरे निशीथे तां राजकन्याम् एकाकिनीं सप्तभूमिकप्रासादप्रान्तगतां मुग्धस्वभावां त्वां वासुदेवं मन्यमानां स्वकीयमिथ्यावक्रोक्तिभिः रञ्जयित्वा वात्स्यायनोक्तविधिना भज इति उपदेशमपि दत्तवान्। किं वदति? वयस्य अनेन विष्णुरूपेण गत्वा, इदानीं विष्णुरूपेण गन्तव्यं कुत्र? कन्यान्तःपुरे। कन्यान्तःपुरे इति कुत्र अस्ति? तत्र राजभवने। निशीथे, रात्रौ तत्र गच्छतु। निशीथे तां राजकन्यां कीदृशीम्? एकाकिनीम्। अनन्तरं कुत्र भवति सा? सप्तभूमिकप्रासादप्रान्तगताम् इति अस्ति। अर्थात् सप्ततलयुत भवनमस्ति, तस्य भवनस्य उपरि भागे तत्र सप्ततलात्मकं भवनं, तस्य सप्तभूमिकप्रासादप्रान्तगताम्, अर्थात् तस्य उपरि भागे अट्टे सा भवति, सा एकाकिनी भवति। तत्र प्रान्तगतां मुग्धस्वभावां, मुग्धस्वभावाम् इति सा मुग्धस्वभावा भवति, अत्यन्त किं वदामः, मृदुलस्वभावा भवति। मुग्धस्वभावां तां त्वां किं करोति? वासुदेवं मन्यमानां, भवान् यदा उपरि एवम् आगच्छति, भवतः रूपादिकं दृष्ट्वा सा भवन्तं वासुदेवम् इति मन्यमाना भवेत्। अर्थात् सा निश्चयेन भवन्तं दृष्ट्वा किं चिन्तयति? भवान् साक्षात् महाविष्णुः इति चिन्तयति, महाविष्णुः इति चिन्तयति इति मन्यमानां। पुनः तत्र गत्वा किं करणीयं? स्वकीय मिथ्यावक्रोक्तिभिः, अर्थात् तत्र गत्वा चाटु उक्तिभिः, स्वकीय चाटु उक्तिभिः वक्रोक्तिभिः रञ्जयित्वा, रञ्जयित्वा इति ताम् अनुकूल्य वात्स्यायनोक्तविधिना भज, इत्युक्ते भवान् भवतः कामविचारान् पूर्णं करोतु इति वदति। अर्थात् भवान् तदेव वात्स्यायनोक्तविधिना भज इति, भवान् भवतः पूर्णरूपेण काममोहान् पूरयतु इति वदति सः। एतद् पूर्णप्रशिक्षणं दत्त्वा इदानीं कौलिकः प्रेषितः रथकारेण। कौलिकोऽपि तदाकर्ण्य तथा रूपः तत्र गत्वा
तामाह इदानीं सः दृष्ट्वा मम तत्र मम यथा तत्र मम पृष्ठतः एकं चित्रं भवन्तः द्रष्टुं शक्नुवन्ति तद् सप्तभूमितलस्य चित्रमस्ति तत्र कौलिकः विष्णुरूपेण आगच्छन् अस्ति तदेव चित्रम् अद्य स्थापितवान् अस्मि पृष्ठतः भवन्तः मम तद् चित्रं द्रष्टुं शक्नुवन्ति प्रसादस्य अट्टे राजकुमारी अस्ति तत्र कौलिकः आगच्छन् अस्ति कौलिकोऽपि तदाकर्ण्य तथा रूपः तत्र गत्वा तामाह तत्र गत्वा सः तां राजकन्याम् एवम् उक्तवान् राजपुत्री सुप्ता किं वा जागर्षि अर्थात राजपुत्री सुप्ता वा भवति अथवा किं वा जागर्षि भवती निद्रिता वा अथवा भवती यदा जागृता अस्ति वा इति पृच्छति अहं तव कृते समुद्रात् सानुरागः लक्ष्मीं विहाय इह आगतः तस्य डायलॉग इति बहु प्रशस्तं डायलॉग वदति सः किं वदति अहं समुद्रात् कुत्र दुग्धसागरे अस्मि क्षीरसागरशयनः अस्मि समुद्रात् भवत्याः उपरि अनुरागेण सानुरागः लक्ष्मीं विहाय महालक्ष्मीं त्यक्त्वा मम पत्नीं विहायैव आगतः क्रियतां मया सह समागमः भवती मया सह समागमं करोतु इति सः वदति सापि गरुडारूढं चतुर्भुजं सायुध कौस्तुभोपेतम् अवलोक्य सविस्मया शयनादुत्थाय प्रोवाच अरे पुरतः एषः गरुडारूढः चतुर्भुजः सायुधः शङ्खचक्र इत्यादिकमस्ति कौस्तुभोपेतः तम् अवलोक्य दृष्ट्वा सविस्मय अत्यन्तम् आश्चर्येण शयनादुत्थाय प्रोवाच भगवन् अहं मानुषी कीटिका अशुचिः भगवान् त्रैलोक्यपावनः वन्दनीयः च कथम् एतद् युज्यते अरे आवयोः समागमः इति कथं युज्यते भवान् कः अहं का अहं तु कीदृशी मानुषी अस्मि कीटिका अस्ति कीटसदृशी अस्ति अशुचि अस्ति भवान् तु भगवान् त्रैलोक्यपावनः त्रिलोकेऽपि अत्यन्तं पावनः पवित्रः वन्दनीयः भवान् तत् कथम् एतद् अस्माकं समागमः युज्यते भगवन् इति सा पृष्टवती कौलिकः बहु चटुलः कौलिकः किं वदति अरे अहं कीदृशः अस्मि सुभगे सत्यमभिहितं भवत्या अरे भवती यद् उक्तवती तत् सत्यमेव अस्ति परन्तु राधा नाम्नी मे भार्या गोपकुल प्रसूता प्रथममासीत् अरे मम प्रथमा पत्नी का आसीत् मम प्रथमा पत्नी राधा आसीत् सा कीदृशी आसीत् अरे सा तु गोपकुले प्रसूता आसीत् सा मे भार्या गोपकुल प्रसूता अस्ति अर्थात यत्र गवां रक्षणं कुर्वन्ति तादृश कुले जाता आसीत् सा त्वम् अत्र अवतीर्णा भवती जानातु सा राधा अस्ति खलु सा राधा इदानीं भवत्याः रूपधारणेन अत्र उपस्थिता अस्ति भवती सा राधा किमस्ति कथमस्ति सा त्वम् अत्र अवतीर्णा मम कृष्णावतारे या राधा आसीत् सा राधा इदानीं किम् अत्र अवतीर्णा भवत्याः रूपेण तेन अहम् अत्र आयातः तेन कारणेन अहम् इदानीम् अत्र आयातः इत्युक्ता सा प्राह एतत् श्रुत्वा सा एवम् उक्तवती भगवन् यद्येवं सा मुग्धस्वभावा सा एवम् उक्तवती यद्येवं तन्मे तातं प्रार्थय सा अपि एवम् उक्तवती तर्हि भवान् गत्वा मम पितरं वदतु एवम् इति वदति यद्येवं तन्मे तातं प्रार्थय मम पितृः समीपं गत्वा भवान् प्रार्थनां करोतु इति वदति तर्हि सा वदति सोऽपि अविकल्पं मां तुभ्यं प्रयच्छति तत्र विकल्पेन विना तस्य कोऽपि संशयः एव न भवति निश्चयेन मां तुभ्यं प्रयच्छति भवते दास्यति इति वदति कौलिकः बुद्धिमान् किं वदति कौलिक आह सुभगे न अहं दर्शनपथं मानुषाणां गच्छामि अरे अहं मनुष्याणां दर्शनपथं न गच्छामि किं पुनः वदति एवं वदति अहम्
अहं कुत्र न गच्छामि, मानुषाणां पुरतः अहं न गच्छामि, किं पुनरालापकरणम्? अरे वार्तालापः तु दूरविषयः, अहं सामान्यतः मानुषाणां पुरतः एव न गच्छामि, तर्हि वार्तालापः कुत्र भवति? नाहं दर्शनपथं मनुष्याणां गच्छामि, किं पुनरालापकरणं? त्वं गान्धर्वेण विवाहेन आत्मानं प्रयच्छ, नो चेत् शापं दत्त्वा सान्वयं ते पितरं भस्मसात् करिष्यामि इति वदति। भस्मसात् करिष्यामि इति। अरे स वदति, इदानीं भवती एवं करोतु, विवाहः 18 प्रकारेण वा 9 प्रकारेण विवाहः भवति, तत्र एकः प्रकारेण गान्धर्वप्रकारः इति यदा अभिज्ञानशाकुन्तले स्वयं आत्मानं ददातु, नो चेत् यदि एवं न करोति, नो चेत् किं भवति? नो चेत् अहं किं करिष्यामि? तत्र भवत्याः पितरं शापं दत्त्वा सान्वयं पूर्णवंशेन सह, सान्वयम्, अन्वयमिति वंशः, सान्वयम् इदानीम् अहं किं करिष्यामि? भस्मसात् करिष्यामि इति वदति। भस्मसात् करिष्यामि, अहं भवतः पूर्ण भस्मसात् करिष्यामि सर्वेषां शापेन इति सः वदति। एतत् श्रुत्वा एवम् अभिधाय गरुडात् अवतीर्य, एतत् सर्वम् उक्त्वा सा गरुडात् अवतीर्य सव्ये पाणौ गृहीत्वा तां सभयां सलज्जां वेपमानां शय्याम् आनयत् इति अस्ति। सा भीता जाता। एवम् एतत् सर्वम् उक्त्वा गरुडात् अवतीर्य, सः गरुडात् पुनः अवतीर्णः जातः। तदनन्तरं किं कृतं? सः अवतीर्य सव्ये पाणौ गृहीत्वा, सव्ये पाणौ गृहीत्वा वामहस्तेन तां गृहीतवान्। वामहस्तेन तां गृहीत्वा किं सा कीदृशा आसीत्? सभया भीता आसीत् सा। सभयां तेन सह लज्जापि आसीत्, सलज्जाम् अनन्तरं किञ्चित् वेपतु अपि आसीत्। वेपतुगात्रां वेपमानां तां शय्यायाम् अनयत्। ततश्च रात्रिशेषं यावत् वात्स्यायनोक्तविधिना निषेव्य प्रत्यूषे स्वगृहम् अलक्षितः जगाम। अनन्तरं रात्रिपर्यन्तम् आरात्रं तत्र तस्य तया सह वासं कृत्वा वात्स्यायनोक्तविधिना निषेव्य तया सह समागमं कृत्वा प्रत्यूषे प्रातःकाले स्वगृहम् अलक्षितः जगाम। तत्र एतत् सर्वं कृत्वा स्वगृहम् अलक्षितः जगाम। प्रातःकाले यदा यदा अन्ये अलक्षितः जगाम, अर्थात् अन्येन केनापि न पश्येत् इति कृत्वा सः अत्यन्तप्रातःकाले प्रत्यूषे एव, अत्यन्तप्रातःकाले सूर्योदयात् प्राक् एव सः किं कृतवान्? अलक्षितः जगाम, अन्ये न पश्येयुः इति सः ततः निर्गतवान्। एवं तस्य तां नित्यं सेवमानस्य कालः याति। एवमेवम् प्रतिदिनं सः रात्रौ विष्णुरूपं धृत्वा आगच्छति, तया सह समागमं करोति। तदनन्तरं प्रातःकाले सूर्योदयात् प्राक् सः निर्गच्छति ततः। एवं तस्य तां नित्यं सेवमानस्य कालः याति, तस्य कालः एवं याति। इदानीं मध्ये किं जायते इति कथायां किञ्चित् ट्विस्ट् भवति। अथ कदाचित् कञ्चुकिनः तस्याः अधरोष्ट्रप्रवाल घण्टनं दृष्ट्वा मिथः प्रोचुः। यदा कदाचित् सा पुरुषसंसर्गवशात्, इदानीं सा राजकन्या, तस्याः निरन्तरं पुरुषसंसर्गः जायते, तेन कारणेन कुत्रचित् तस्याः अधरोष्टयोः कुत्रचित् घण्टनादिकं दृष्ट्वा मिथः प्रोचुः। तौ कञ्चुकिनः परस्परं भाषणं कृतवन्तौ। तस्याः शरीरे पुरुषसंसर्गलक्षणानि दृष्ट्वा एतौ परस्परं एते वदन्ति, पश्यत अस्याः राजकन्यायाः पुरुषोपभुक्तायाः इव शरीरावयवाः विभाव्यन्ते। अरे एतां दृष्ट्वा इदानीम् एतस्याः पुरुषसंसर्गः जातः इति दृश्यते। तत् कथमयं सुरक्षितेऽपि अस्मिन् गृहे
एवं विधः व्यवहारः। अरे वयं सर्वे राजपुरुष अत्र अत्र सर्वे सर्वविध सुरक्षाः सन्ति, एतत् सर्वे सर्वे यदा भवन्ति तथापि तत्र कथम् अत्र एवं भवति, कश्चन पुरुषः एतस्मिन् कथम् आगन्तुं शक्नोति, एवं कथम् एवं व्यवहारः भवति एतस्य अन्तः, तद् राज्ञे निवेदयामः। कञ्चुकिनः वदन्ति एतद् इदानीम् अस्माभिः राजा बोधनीयः, कारणम् एवमेवं भवति इति। एवं निश्चित्य सर्वे समेत्य राजानं प्रोचुः। सर्वे तत्र राज्ञः समीपम् आगतवन्तः। कञ्चुकिनः ते राज्ञः समीपम् आगत्य एवं राजानं ते मिलित्वा ते उक्तवन्तः। किम् उक्तवन्तः? देव, वयं न विद्मः, परं सुरक्षितेऽपि कन्यान्तःपुरे कश्चित् प्रविशति, तद्देवः प्रमाणम् इति वदति इति। अर्थात् वयं न विद्मः, ते किं वदन्ति, तत्र वयं न विद्मः, वयं न जानीमः, परं सुरक्षितेऽपि, अत्यन्तं सुरक्षितमस्ति कन्यान्तःपुरं, तदापि तत्र कश्चित् प्रविशति, कश्चन पुरुषः तत्र आयाति, तद्देवः प्रमाणम्, अर्थात् देवः प्रमाणम् इति तस्य उपरि सत्यं कृत्वा भवतः उपरि प्रमाणं कृत्वा वयं वदामः तत्र कश्चन तत्र आयाति इति अस्ति। तच्छ्रुत्वा राजा तत्र अतीव किं जातः, तस्य अत्यन्त व्याकुलता जाता। तद्देवः प्रमाणम् इति राजा अतीव व्याकुलितचित्तः जातः। तस्य स्वाभाविकं, तस्य पुत्री अस्ति, तत्र पुत्र्याः समीपं कोऽपि अपरिचितः कश्चन, सा अविवाहिता, तर्हि तस्याः समीपं कोऽपि अन्यः पुरुषः तत्र आगच्छति, तया सह समागमः अस्ति इति श्रुत्वा सः पिता अस्ति, तस्य दुःखम् अभवत्, सः व्याकुलितचित्तः जातः, अत्यन्त व्याकुलः जातः, मनस्तापः जातः। सः एवम् अचिन्तयेत्, तस्यापि दुःखमस्ति, पुत्रीति जाता महतीह चिन्ता, कस्मै प्रदेयेति महान् वितर्कः। तस्य पितुः दुःखं, सः वदति दत्वा सुखं प्राप्स्यति वा न वा इति कन्यापितृत्वं खलु नाम कष्टम् इति वदति। कन्यापितृत्वं किञ्चित् कष्टकरमस्ति इति वदति। किमर्थं कन्यापितृत्वं कष्टकरमिति? महती चिन्ता भवति, पुत्री जाता भवति चेत् कस्मिन् विषये, सा कस्मै प्रदेया, कारणं तस्याः जीवनम् उत्तमं भवेत्, तदर्थं सा कस्मै प्रदेया इति महान् वितर्कः भवति मनसि, पितुः मनसि भवति। यदा दत्वापि सुखं प्राप्स्यति वा न वा, एकवारं सा विवाहं कृत्वा तां दद्मः वयं, तदनन्तरमपि सा सुखं प्राप्नोति वा न वा इति तत्र पुनः इतोपि दुःखम्। अन्ततो गत्वा पितृत्वं न कन्यापितृत्वं खलु नाम कष्टम् इति, कन्यापितृत्वं नाम किञ्चित् चिन्ताजनकमस्ति, किञ्चित् दुःखकरमस्ति इति सः वदति। तत्र कन्यापितृत्वं नाम किञ्चित् एतत् निश्चयेन अत्यन्तं कष्टमस्ति इति वदति। तद् एकभागं सः वदति। अपरन्तु यदि गृहे स्त्रियः यदि तादृशं कुर्वन्ति चेदपि कष्टं भवति, तत्रापि सः वदति यदा कन्यापितृत्वं दुःखकरं, तेन सह अपरमपि वदति नद्यश्च नार्य। पश्यतु, अत्र यत्किमपि अस्ति तत्सर्वं विष्णुशर्मा राजपुत्रान् बोधयति। तर्हि अत्र कुत्रचित् अंशेषु तत्र तत्त्वबोधः भवति, समाजहितं भवति। नद्यश्च नार्यश्च सदृक् प्रभावा, तुल्यानि कूलानि कुलानि तासां, तोयैश्च दोषैश्च निपातयन्ति, नद्यो हि कूलानि कुलानि नार्यः इति वदति। तत्र कथं भवति, नद्यः च नार्यः च, नदीनां नारीणां च प्रभावः समानः भवति। तत्र एकमस्ति कूलम् इति, अपरमस्ति कुलम् इति। नदीनां कूलं भवति, तटं भवति, तटद्वयं, स्त्रीणां कुलं भवति इति। तत्र कथं भवति, नदीनां नारीणां, नद्यश्च नार्यश्च सदृक् प्रभावा इति, तत्र प्रभावः समानः अस्ति। कथं? तत्र एवमस्ति,
सदृक् प्रभावा तुल्यानि भवन्ति। कथमस्ति? कुलानि कूलानि तासां, नद्याः यथा तटे तथा नार्याः कुले तथा भवति। इत्युक्ते तस्य कथं समन्वयः इत्युक्ते तद्वदति अग्रे, तोयैश्च दोषैश्च निपातयन्ति। यदि नद्यां यदि अत्यन्तम् अधिकजलप्रवाहः भवति चेत् किं भवति? तटद्वयमपि निपातयन्ति, तटद्वयमपि नश्यन्ति, कूलानि नश्यन्ति। स्त्रियः दुष्टाः भवन्ति गृहे, तर्हि किं भवन्ति? नार्यः व्यभिचारादिभिः स्वदेशैः किं भवति? कुलद्वयमपि नाशयति। कुत्र कुत्र कुलद्वयं? स्वकुलं पतिकुलं च नाशयति इति। यदि व्यभिचारयुक्तैः स्त्रीभिः कुलद्वयं, नद्याः अपि कुलद्वयं, स्त्रीणां कुलद्वयम् इति तत्र किञ्चित् समानतां समन्वयं दर्शयति सः। नद्यश्च नार्यश्च सदृक् प्रभावाः तुल्यानि कूलानि कुलानि तासां तोयैश्च दोषैश्च निपातयन्ति। तोयैः इत्युक्ते जलेन किं करोति? कूलानि नाशयन्ति। स्त्रियः तु स्वदोषैः किं भवन्ति? एतदपि भवति। तदेव नद्यो हि कुलानि नार्यः निपातयन्ति इति तस्य आशयः। इतोपि एकः श्लोकः अस्ति, तदहं त्यजामि, एवं समानमस्ति। तत्र अग्रे गच्छामः। एवं बहुविधं विचिन्त्य देवीं रहस्थां प्रोवाच। अर्थात् एतत् सर्वं स ज्ञात्वा रहस्थां प्रोवाच इत्युक्ते एवं एतत् सर्वं रहसि स पत्नीम् आहूय एतत् सर्वं सः प्रोवाच। देवी ज्ञायता किमेते कञ्चुकिना वदन्ति। अरे ज्ञायतां भवत्या एतत् किम् एते कञ्चुकिनः वदन्ति, एते सेवकाः किं वदन्ति इति तद् भवती जानातु। यद् वदन्ति तत् सत्यं किम् इति किं करोतु इति। कस्य कृतान्तः कुपितः येन एतदेवं क्रियते, कस्य कृतान्तः कुपितः येन एतदेवं क्रियते। अर्थात् एतत् कञ्चुकिनः यद् वदन्ति तत् सत्यमस्ति वा न वा इति भवती एकवारं परिशील्य मां सूचयतु। यदि तादृशं कोऽपि करोति, यदि कस्य कृतान्तः कुपितः येन तदेवं क्रियते, अर्थात् तस्य मम विषये महान् कोपः अस्ति, कुपितः अस्ति, यदि भवति तद् एतदेवं क्रियते इति, यः एतदेवं क्रियते तस्य उपरि अहं कुपितः भवामि, कस्य उपरि अहं कुपितः भवामि इत्युक्ते तस्य आशयः यः कोऽपि वा भवतु निश्चयेन अहं तं मारयामि इति तस्य आशयः। देवी अपि तदाकर्ण्य व्याकुलीभूता सत्वरं कन्यान्तःपुरे गत्वा तां खण्डिताधरां नखविलिखितशरीरावयवां दुहितरम् अपश्यत्। इदानीं सा तत्र गतवती, पुत्रीं दृष्टवती, यत् कञ्चुकिभिः उक्तं तत् सत्यमिति ज्ञातवती। सा खण्डिताधरा आसीत्, तस्याः अधरेषु खण्डहनम् आसीत्, नखविलिखितशरीरावयवा आसीत्, पुरुषसंसर्गेण नखविलिखितशरीरावयवा दुहितरं पुत्रीम् अपश्यत्, दृष्टवती सा। आह पापे कुलकलङ्ककारिणी। किमेवं सा एवं बहु दुःखम् अनुभूतवती। कुलकलङ्ककारिणी, किमेवं शीलखण्डनं कृतम् इति सा दुःखिता माता राज्ञी। सा कुपिता जाता, तस्याः उपरि कुलकलङ्क कृतवती सा भवती। पापा दुष्टे, किमर्थं भवती एवं शीलखण्डनं भवत्या कृतम्? अर्थात् भवती किमर्थम् एवं कुलस्य कलङ्कं कृतवती, एवं किमर्थं चरित्रभ्रंशं कृतवती? कः इदानीं पृच्छति, कोऽयं कृतान्त अवलोकितः त्वत्सकाशम् अभ्येति, तत् कथ्यतां मम अग्रे सत्यम्। इदानीं भवती सत्यं वदतु, कः एतादृशं भवत्या सह कृतवान्, कः सः भवत्याः समीपम् आगच्छति, तत् कथ्यतां मम अग्रे सत्यम् इति सा राज्ञी महाराणी एतम् उद्दिश्य वदति। इति कोपाटोपविशङ्कटं वदन्त्याम्, एवमस्ति, वदत्याम् इति कोपाटोपविशङ्कटं वदत्यां मातरि
राजपुत्री भयलज्जानत आननं प्रोवाच। एषा किं वदेत्? एषा इदानीं महाविष्णु प्रतिदिनम् आगच्छति इत्येव अस्ति तत्र पुरतः प्रतिदिनम्। एषा किं वदति? कोपाटोपविशङ्कटं वदत्याम्, अर्थात् अत्यन्त कोपेन नेत्रे विशाले यथा स्यादां तथा माता यदा उक्तवती तदा मातरि राजपुत्री भय लज्जानताननं, भयेन लज्जया च आनताननं मुखं किञ्चित् अधः कृत्वा प्रोवाच, अम्बे अम्ब, साक्षात् नारायणः प्रत्यहं गरुडारूढः निशि समायाति। एतद् वदति सा। किं वदति? साक्षात् भगवान् महाविष्णुः प्रत्यहं प्रतिदिनं गरुडारूढः निशि रात्रौ प्रतिदिनम् आयाति समायाति चेत् असत्यं मम वाक्यं तत्त्वचक्षुषा विलोकयतु निगूढतरा निशीथे भगवन्तं रमाकान्तम् इति। यदि भवत्यै मम विश्वासः यदि न भवति, यदि मम वाक्यम् असत्यमिति भवती चिन्तयति, तत्त्वचक्षुषा भवती स्वचक्षुषा विलोकयतु, तत्पश्यतु। किं कथं? निगूढतरा बहु रहस्येण निशीथे भगवन्तं रमाकान्तं। हे भगवान् रमाकान्तः महाविष्णुः रात्रौ आयाति, भवती अत्यन्तं रहस्यं तां पश्यतु रात्रौ इति। तच्छ्रुत्वा सापि प्रहसितवदना पुलगाङ्कित सर्वाङ्गी सत्वरं गत्वा राजानमूचे। अर्थात् सापि एतत् श्रुत्वा बहु आनन्दिता जाता। अरे स्वपुत्री इदानीं भगवता विष्णुना इदानीं ऊढा, तर्हि इतोपि आनन्दस्य कः विषयः? प्रहसितवदना पुलगाङ्कित सर्वाङ्गी, तस्याः शरीरे पूर्णं पुलकः जातः। पुलगाङ्कित सर्वाङ्गी सत्वरं शीघ्रं गत्वा राजानम् ऊचे। राजानम् उक्तवती किं? देवा दिष्ट्या वर्धसे। इदानीं किमस्ति? देवा दिष्ट्या वर्धसे अर्थात् किमस्ति? इदानीं सर्वं वर्धते अस्माकं। नित्यमेव निशीथे भगवन् नारायणः कन्यका पार्श्वे अभ्येति। अरे प्रतिदिनं रात्रौ साक्षात् भगवान् नारायणः विष्णुः कन्यका पार्श्वे अभ्येति, अस्माकं पुत्र्याः समीपम् आयाति। तेन विष्णुना गान्धर्वविवाहेन सा विवाहिता अस्ति, गान्धर्वेण विधिना सा विवाहिता अस्ति। तदद्य त्वया मया च रात्रौ किं करणीयं? वातायनगताभ्यां निशीथे द्रष्टव्यम्। अद्य रात्रौ वयं कुत्र गच्छामः? वातायनं गच्छामः। तत्र वातायनगताभ्याम् अस्मभ्यां तत्र किं करणीयं? निशीथे द्रष्टव्यं। यतो न स मानुषैः सह आलापं करोति। किमर्थं रहस्यरूपेण द्रष्टव्यं? किमर्थम् इत्युक्ते सः मानवैः सह मानुषैः सह वार्तालापं न करोति। तच्छ्रुत्वा हर्षितस्य राज्ञः तद्दिनं वर्षशतप्रायमिव कथञ्चित् जगाम। एतत् ज्ञात्वा तस्य इदानीं सः रात्रि प्रतीक्षा करोति। रात्रौ आयाति, सः महाविष्णुः आयाति, तदा द्रष्टव्यमिति तस्य दिनम् एकदिनं कदाचित् एवं भवति खलु, यदा त्वरा भवति, आकाङ्क्षा भवति, एकदिनं कस्य अभवत् इति? वर्षशतप्रायमिव। तस्य यदा 100 वर्षाणि इव एकदिनं रात्रिपर्यन्तं कथञ्चित् जगाम इति अस्ति। इदानीम् अस्माकं राजा प्रतीक्षां करोतु। रात्रौ महाविष्णुदर्शनाय यदा एतस्य कथायाः वयम् एतस्य उत्तरार्धं वयम् अग्रिमे सप्ताहे पश्यामः। अग्रिमे सप्ताहे महाविष्णोः का गतिः भवति, तदनन्तरम् एतस्याः कथायाः अन्तिमभागः उत्तरार्धः अग्रिमे भागे भवति। तदनन्तरं पुनः इतोपि अग्रे कथाः भवन्ति। इदानीं सत्वरं काकी कनकसूत्र कृष्णसर्पकथा इति कथा अग्रे भवति। एतस्याः कथायाः समाप्त्यनन्तरम् इदानीं वयम् अत्र तिष्ठामः। शान्तिमन्त्रेण सह वयं समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। अग्रिमे रविवासरे पुनः सायङ्काले 6 वादने पुनर्मिलामः।
धन्यवादः। धन्यवादः महोदय।